श्रीहरि श्री विष्णु सहस्रनाम स्तोत्रम। त्वमेव माता च पिता त्वमेव त्वमेव बंधुश्च सखा त्वमेव त्वमेव विद्या द्रविड़ं त्वमेव त्वमेव सर्वं मम देव देव। ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम। यस्य स्मरणमात्रेण जन्म संसारबन्धनाद् विमुच्यते। नमस्तस्मै विष्णवे प्रभु विष्णवे नमः। समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे वैशम्पायनुवाच। श्रुत्वा धर्मान् शेषेण पावनान् च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवाशुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्मुवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सत्तोत्थितः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायस्तुवन्नमस्यस्ति यजमानस्तमेव च। अनादनधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। ईश मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां योऽव्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यशमिश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वकटकारो भूतभव्यभवत्प्रभो भूतकृतभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेषु च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः ईताडुर्भूतार्धरणधरभ्यः सम्भवो भावनो भर्ता प्रभुः प्रभुईश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनधनो धाता विधाता धातुरुत्तमः प्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्पष्टः स्तविष्टः स्तविरो ध्रुवाग्रहः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्तिग्धां पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनमी मेधावी विक्रमाक्रमानुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मविश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादर्च्युतः विशाखपिरमे आत्मा सर्वयोगविनिहृतः वसुर्वसुम्नाः सत्यः समात्मा संवितः समामोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्वभाः अमृतः शाश्वतः ईस्ताडुर्भरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कवि लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्वेहुश्चतुर्दृष्टचतुर्भुजः भ्राजशृणुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुपेन्द्रो वामनः प्रांशुर्मोघासुचिरुवर्जितः तीन्द्रः सङ्ग्रहः सर्गोधितात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुवतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् मे आत्मा महाधृतिर्महेशवासो महीभर्ता श्रीनिवासः ततां गतिः अनिरुद्धासुरानन्दो गोविंदो गोविदाम्पति मरीचिर्दम्नो हंसः सुपर्णो भुजुगोत्तमः हिरण्यनाभः सुत्पाः पद्मनाभः प्रजापति अमृत्यु सर्वदिक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मषडः शास्ता विसुतात्मा सुरारिः
गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषः तृग्वी वाचस्पतिरुदारधीः अग्रणीर्गामडीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातावर्तनो न वृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभू सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः विशाही विशुभो विष्णुर्विष्पर्वा विशोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिवविष्टः प्रकाशनः ओजस्तेजोदुतिधरा प्रकाशात्मा प्रतापनः ऋद्धा स्पष्टाक्षरो मन्तश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदा प्रभो युगादिकृतकावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजिदनन्तजितिष्ठो अविशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषा क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासुवानुजः अपां निधरधिष्ठानं प्रमन्ता प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः शोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्ता पद्मी पद्मनभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतमहद्धृद्धो वृद्धात्मा महाक्षो गरुडध्वजः तुलः शर्भो भीमः समयज्ञो हविर्हरि सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवाक्षो भडो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परध्रुवि परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविद्युतमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो आयुर्धोक्षुजः ऋतु सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरिस्ताडो प्रमाणं बीजमव्ययमर्थो वनर्थो महाकोशो महाभोगो महाधनः अनिर्विड्यः स्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमा क्षामः समीहनः यज्ञिज्यो महेजस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सुवसो व्यापी नैकात्मा नैककर्मकृतवत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी तदसक्षरमक्षरमभिज्ञाता सहस्रासुरविधाता कृतलक्षणः गभक्तिनेमिः तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरु उत्तरो गोपतिर्गोपता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमः पुरजितपुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः तात्वाताम्पति जीयो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो वन्तकः अजो महारः स्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महासिंहः कृतान्तकृत् महावराहो गोविन्दः सुशेषणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधराः वेदाः स्वाङ्गो वचितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरुदारुणो द्रविडप्रदः दिविस्पृक्सुवर्दुव्यासो वाचस्पतिर्योनिजः त्रिसामासां गहसां निर्वाणं भेषजं भिषगसन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः
गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावना श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छः संगः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तित्यन्न संशया उदीर्णः सर्वतक्षुरनीशा शाश्वती स्थिरः भूषयो भूषणो भूर्तिर्विशोका शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरी शूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनंतो धनंजय ब्रह्मणयो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि स्तभ्यः स्तौ प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्ति रनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्नाः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः तु यामुना भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो धुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकतः शतमुताननः एको नैकः सवाकः किं यत्पद्मनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदीवीरः विषमाशून्यो धृताशीर्चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृकोतुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो अनवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुवस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरुक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः परजन्यः पावनो नीलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्युतृतापनः न्यग्रोधो दुम्बरो अश्वस्थश्चाणूराम्रनिषूदनः सहस्रार्चिः सप्तजीवः सप्तैधाः सप्तवाहनः अमूर्तिर्नघो वचिन्तो भयकृतभयनाशनः अणुबृहत्कृशः स्थूलो गुरुभिन्नुर्गुणो महान् अथितः स्वधितः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः तुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वां सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्यो वरः प्रीकृतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिरोद्भुव्युः रविरविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विड्यः सदामर्षिलोकाधिष्ठानामद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणा अरौद्रः कुण्डली चक्रे विक्रम्योर्जिशासनः शब्दातिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमिडाम्बरः विद्वतमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तशेरजितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूरुभो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जञ्जनमादिर्भीमो भीमपराक्रमः आधारनिलयो अधाता पुष्पहासः प्रजागरः उद्वर्गः तत्पथाचारः प्राणदः प्रणवः पडः
प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञवृद्धज्ञकृद्धज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्धज्ञगुह्यः मन्नमन्नादयो च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टाख्यतीशः पापनाशनः शङ्खवृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तेत न शुभं प्राप्नुयात् किञ्चित् सोऽमुत्रे च मानवः क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धा स्यात् क्षुद्रः सुखमुवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यः तदोत्थाय शुचियस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकृतेः यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदापनोति वीरं तेजश्च विन्दति भवत्यरोगोऽद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयानमुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गारणयति तरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्रियो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवो भक्तानां शुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैयोपजायते इमं स्तवं धीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति सेदिति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे देवसचन्द्रार्कनक्षत्राखं दिशो भूर्महो दधि वासुदेवस्य वीरेण विरधितानि महात्मनः चतुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्यायुक्षेत्रं क्षेत्रज्ञेयो च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युता ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनादेको विष्णुर्महद्भूतं पृथग्भूतान्येकशा त्रिलोकाव्यापभूतात्मा भुङ्गक्ते विश्वभुग्भया इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्दिच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सद् श्रीमहाभारते शतसाहस्रयां संहितायां वैयासिक्यामानुशासनके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रम् हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।